हरिः नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्य महामते। महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। श्रीगार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन् योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्यमनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये नॄणां क्षिप्रं धर्मार्थसाधनम्। आद्यन्ति मानवाः सर्वे धनाभावेन केवलम् सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्म विद्यापि केन मृत्युविनाशिनी। सर्वेषां सारभूतैका विद्यानां केन कीर्तिता प्रत्यक्ष सिद्धिदा ब्रह्मन् तामाचक्ष्व दयानिधे। सनत्कुमार उवाच। साधु पृष्टं महाभागा सर्वलोकहितैषिणीः महतामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्म विष्णु महादेव महेन्द्रादि महात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मी नाम सहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनस्तज्जपाज्ञापि सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मी दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य आनन्दकरमचिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः अनुष्टुप् छन्दः विष्णुमाया शक्तिः महालक्ष्मी परा देवता श्रीमहालक्ष्मी प्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। ध्यानम् पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुबिम्बवदनां रत्नाभरणभूषितां वरदाभयहस्ताभ्यां ध्यायेच्चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयाळुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणी। हरिः ओम्। नित्यागतानन्त नित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी। महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी। ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमा शक्तिर्मातृका बीजरूपिणी। नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययिनी चैव स्वप्रकाशात्मरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचनी। भद्रकाली कराली च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा। चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजननी देवी त्रैलोक्यविजयोत्तमा। सिद्धलक्ष्मी क्रिया लक्ष्मीर्मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चैन्द्री दाक्षायणी शिखा। प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमा देवी ब्रह्म विद्या प्रदायिनी। अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा। कालिका पञ्चिका वाग्नि हविः प्रत्यधिदेवता देवमाता सुरेशाना वेदगर्भाम्बिका धृतिः। संख्या जातिः क्रिया शक्तिः प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्य सङ्काशा चन्द्रिका चन्द्ररूपिणी। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी ब्राह्मी सर्वदेव नमस्कृता। दुर्गा सेव्या कुबेराक्षी करवीरनिवासिनी। जया च विजया चैव जयन्ती च पराजिता। कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी। सर्वज्ञशक्तिः श्रीशक्तिर्ब्रह्म विष्णु शिवात्मिका। इडा पिङ्गलिका मध्या मृणाली तन्तुरूपिणी। यज्ञेशानी प्रधा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रदा देवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। व्रतिनी मेनका देवी ब्रह्माणी ब्रह्मचारिणी। एकाक्षरपरा तारा भवबन्धविनाशिनी। विश्वम्भरा धरा निराधाराधिकस्वरा। राका कुहूरमावास्या पूर्णिमानुमति द्युतिः। सिनीवाली शिवावस्या वैश्वदेवी पिसङ्गिला। पिप्पला च विशालाक्षी रक्षोघ्नी वृष्टिकारिणी। दुष्टविद्रावणी देवी सर्वोपद्रवनाशिनी। शारदा सरसन्धाना सर्वशस्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी। अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा पगा। समुद्रवसना वासा ब्रह्माण्डश्रेणि मेखला। पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा। रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी। कालिका चक्रिका देवी सत्या तु वटुका स्थिता। तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी। विश्वम्बरधरा कर्त्री गणार्गणविभञ्जनी। सन्ध्या रात्रि दिवा ज्योत्स्ना कला काष्ठा निमेषिका। उर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी। कपिला कीलिका शोका मल्लिका नवमल्लिका। देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका। कौशिकी वैदिकी देवी सौरी रूपाधिकातिभा। दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा। श्री सौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका। श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च। श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मनीषिणी। विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी। महेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी। अवस्थात्रय निर्मुक्ता गुणत्रय विवर्जिता। येषणत्रय निर्मुक्ता सर्वरोगविवर्जिता। योगिध्यानान्तगम्या च योगध्यानपरायणा। त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मवती कृतिः। गौतमी गोमती गौरी ईशाना हंसवाहिनी। नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा। चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा। स्तम्भिनी क्षोभिणी मारी ब्राह्मिणी शत्रुमारिणी। मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दशवायुजयाकारा कला षोडश संयुता। काश्यपी कमला देवी नादचक्रनिवासिनी। मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी। अविद्या सार्वरी भुञ्जा जम्भासुरनिबर्हिणी। श्रीकाया श्रीकला शुभ्रा कर्म निर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा। श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी। मृतसञ्जीवनी मैत्री कामिनी कामवर्जिता। निर्वाणमार्गदा देवी हंसिनी कालिका क्षमा। सपर्या गुणिनी भिन्ना निर्गुणा खण्डितशुभा। स्वामिनी वेदिनी सख्या शाम्बरी चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री सिकिनी सोमसंहतिः। चिन्तामणिश्चिदानन्दा पञ्चबाणप्रबोधिनी। बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका। सन्ध्या बलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा। वासवी वारुणी सेना कुलीका मन्त्ररञ्जनी। जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा। मन्त्रब्राह्मण विद्यार्था नादरूपा हविष्मती। अधर्वणि श्रुतिः शून्या कल्पना वर्जिता सती। सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः। अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वभर्त्री क्षराक्षरा। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवी रेखा सूर्यमण्डल संस्थिता। सोममण्डल मध्यस्था वह्निमण्डल संस्थिता। वायुमण्डल मध्यस्था व्योममण्डल संस्थिता। चक्रिका चक्र मध्यस्था चक्रमार्ग प्रवर्तिनी। कोकिलाकुल चक्रेशा पक्षतिः पङ्क्ति पावनी। सर्वसिद्धान्त मार्गस्था षड्वर्णा वरवर्जिता। शतरुद्रहरा हन्त्री सर्वसंहारकारिणी। पुरुषा पौरुषी तुष्टिः सर्वतन्त्र प्रसूतिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता। व्योमकेशाखिल प्राणा पञ्चकोश विलक्षणा। पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा। जगज्जराजनित्री च पञ्चकर्म प्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। 18 चतुष्षष्टि पीठिका विद्यया युता। कालिका कर्षण श्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मीर्जरा मरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिर्देव माता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्ट विभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्बरी महाशोणा गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्ता सर्वविद्याधिदेवता। मन्त्रव्याख्यान निपुणा ज्योतिषशास्त्रैकलोचना। इडा पिङ्गलिका मध्य सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहो श्रोणी वेला बहिर्बलिः। जम्भिनी जृम्भिणी जृम्भकारिणी गणकारिका। शरणी चक्रिका अनन्ता सर्वव्याधिचिकित्सकी। देवकी देवसंकाशा वारिधिः करुणाकरा। सर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्धमात्रा परा सूक्ष्मा सूक्ष्मार्धार्धपरा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा। सबन्ध्वानन्द सन्दोहा व्योमाकारा निरूपिता। गद्य पद्मात्मिका वाणी सर्वालङ्कार संयुता। साधुबन्ध पदन्यासा सर्वौका घटिकावलिः। षट्कर्मा कर्कशाकारा सर्वकर्म विवर्जिता। आदित्यवर्णा चापर्णा कामिनी वररूपिणी। ब्रह्माणि ब्रह्म सन्ताना वेदवागीश्वरी शिवा। पुराणन्याय मीमांसा धर्मशास्त्रागमश्रुता। सद्यो वेदवती सर्वा हंसी विद्याधिदेवता। विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणी वारुणाराध्या सर्वकर्म प्रवर्तिनी। एकाक्षरपरा युक्ता सर्वदारिद्र्यभञ्जिनी। पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत्। एकमूर्तिस्त्रयी मूर्तिर्मधुकैटभभञ्जनी। साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी। जाग्रन्ती सर्वसम्पत्तिः सुषुप्ता स्वेष्टदायिनी। कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना। सर्वावासा सुवासा च बृहत्सृष्टिश्च साक्वरी। छन्दो गणप्रतिष्ठा च कल्माशी करुणात्मिका। चक्षुष्मती महाघोषा खड्गचर्मधरासनिः। शिल्पवैचित्रविद्योता सर्वतो भद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्य निबन्धना। सर्ववेदार्थ सम्पत्तिः सर्वशास्त्रार्धमातृका। अकारादिक्षकारान्तमात्रा वर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्तविमानस्था हंसारूढा शशिप्रभा। भवानी वासना शक्तिराकृतिस्थाखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणप्रिया। समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया घृणा। नामाक्षरपदा देवी उपसर्गनखाञ्चिता। निपातोरुद्वयी जङ्घा मातृका मन्त्ररूपिणी। आसीना च शयाना च तिष्ठन्ती धावनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा तदाकृतिः। समासतद्धिताकारा विभक्तिवचनात्मिका। स्वाहाकारा स्वधाकारा श्रीपत्यर्धाङ्गनन्दिनी। गम्भीरा गहना गुह्या योनिलिङ्गार्धधारिणी। शेषवासुकि संसेव्या चपला वरवर्णिनी। कारुण्याकार सम्पत्तिः कीलकृन्मन्त्रकीलिका। शक्तिबीजात्मिका सर्वमन्त्रेष्टा अक्षयकामना। आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना। सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्म सनातनी। अविद्या वासना माया प्रकृतिः सर्वमोहिनी। शक्तिर्धारण शक्तिश्च चिरचिच्छक्तियोगिनी। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी। विराट् स्वाहा स्वधा शुद्धा निरूपास्तिः सुभक्तिगा। विरूपिता द्वयी विद्या नित्या नित्यस्वरूपिणी। वैराजमार्ग सञ्चारा सर्वसत्पथदर्शिनी। जालन्धरी मृडानी च भवानी भवभञ्जनी। त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी। नादातीता स्मृतिः प्रज्ञा धात्री रूपा त्रिपुष्करा। पराजिता विधानज्ञा विशेषितगुणात्मिका। हिरण्यकेशिनी हेमा ब्रह्मसूत्रविचक्षणा। असङ्ख्येय पदार्थान्तस्वरव्यञ्जन वैखरी। मधुजिह्वा मधुमती मधुमासोदया मधुः। माधवी च महाभागा मेघगम्भीरनिस्वना। ब्रह्म विष्णु महेशादि ज्ञातव्यार्थविशेषगा। नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा। भ्रूमध्ये भास्कराकारा सर्वताराकृतिर्हृदि। कृत्तिकादिभरण्यन्त नक्षत्रेश्चर्चितोदया। ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मति जीविका। ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता। वैराजोत्तम साम्राज्या कुमार कुशलोदया। भगला भ्रमराम्बा च शिवदूती शिवात्मिका। मेरुविन्द्याधिसंस्थाना काश्मीरपुरवासिनी। योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता। सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः। सुप्रजाता सुवीर्या च सुपोषा सुपतिः शिवा। सुगृहा रक्तबीजान्ता हतकन्दर्पजीविता। समुद्रव्योम मध्यस्था समबिन्दु समाश्रया। सौभाग्यरस जीवातुः सारा सार विवेकधृक्। त्रिवल्यादि सुपुष्टाङ्गा भारती भरताश्रिता। नाद ब्रह्ममयी विद्या ज्ञान ब्रह्ममयी परा। ब्रह्मनाडी निरुक्तिश्च ब्रह्म कैवल्य साधना। कालकेय महोदार वीर विक्रमरूपिणी। बडबाग्निशिखा वक्त्रा महाकबलतर्पणा। महाभूता महादर्पा महासारा महाक्रतुः। पञ्चभूता महाग्रासा पञ्चभूतादिदेवता। सर्वप्रमाणा सम्पत्तिः सर्वरोगप्रतिक्रिया। ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषिणी। शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी। हेममाला शिखामाला त्रिशिखा पञ्चलोचनी। सर्वागम सदाचारा मर्यादा यातु भञ्जनी। पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामि रूपिणी। सामगान समाराध्या श्रोतृकर्णरसायना। जीवलोकैक जीवातुर्भद्रोदार विलोकना। तटित्कोटिल सत्कान्तिस्तरुणी हरिसुन्दरी। मीननेत्रा च नेन्द्राक्षी विशालाक्षी सुमङ्गला। सर्वमङ्गल सम्पन्ना साक्षान्मङ्गलदेवता। देहि हृद्दीपिका दीप्तिर्जिह्म पाप प्रणाशिनी। अर्धचन्द्रोलसद्धंष्ट्रा यज्ञवाटी विलासिनी। महादुर्गा महोत्साहा महादेव बलोदया। ढाकिनीढ्या शाकिनीढ्या साकिनीढ्या समस्तजुट। निरङ्कुशा नाकि वन्द्या षडाधाराधिदेवता। भुवन ज्ञान निःश्रेणी भुवनाकार वल्लरी। शाश्वती शाश्वताकारा लोकानुग्रहकारिणी। सारसी मानसी हंसी हंसलोकप्रदायिनी। चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा। सुखप्राणिशिरोरेखा सददृष्टप्रदायिनी। सर्वसाङ्कर्य दोषघ्नी ग्रहोपद्रवनाशिनी। क्षुद्रजन्तुभयघ्नी च विषरोगादिभञ्जनी। सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणी। कलिदोषप्रशमनी कोलाहलपुरस्थिता। गौरी लाक्षणिकी मुख्या जगन्याकृतिवर्जिता। माया विद्या मूलभूता वासवी विष्णुचेतना। वादिनी वसुरूपा च वसुरत्नपरिच्छदा। छान्दसी चन्द्रहृदया मन्त्रा स्वच्छन्द भैरवी। वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका। पीताम्बरमयी चञ्चत् कौस्तुभा हरिकामिनी। नित्या तज्झा रमा रामा रमणी मृत्युभञ्जनी। ज्येष्ठा काष्ठा धनिष्ठान्ता शराङ्गी निर्गुणप्रिया। मैत्रेयी मित्रविन्दा च शेष्य शेषकलाशया। वाराणसी वासलभ्या आर्या वर्तजनस्तुता। जगदुत्पत्ति संस्थान संहारत्रय कारणा। त्वमम्ब विष्णु सर्वस्वं नमस्तेऽस्तु महेश्वरी। नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये। सिद्धलक्ष्मीर्महाकाली महालक्ष्मीर्नमोऽस्तु ते। सद्यो जाताधिपञ्चाग्निरूपा पञ्चकपञ्चकम्। यन्त्रलक्ष्मीर्भवत्यादिराद्याद्येते नमो नमः। सृष्ट्यादिकारणाकार वितते दोषवर्जिते। जगल्लक्ष्मीर्जगन्मातर्विष्णुपत्नी नमोऽस्तु ते। नवकोटि महाशक्ति समुपास्य पदाम्बुजे। कनत्सौवर्णरत्नाढ्य सर्वाभरणभूषिते। अनन्त नित्य महिषी प्रपञ्चेश्वर नायकी। अत्युच्छ्रित पदान्तस्थे परमव्योमनायकी। नाकपृष्ठगताराध्ये विष्णुलोकविलासिनी। वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते। रङ्गनायकि भूपुत्री कृष्णे वरदवल्लभे। कोटिब्रह्मादि संसेव्ये कोटिरुद्रादिकीर्तिते। मातुलुङ्गमयं खेटं सौवर्णचषकं तथा। पद्मद्वयं पूर्णकुम्भं कीरं च वरदाभये। पाशमङ्कुशकं शङ्खं चक्रं शूलं कृपाणिकां। धनुर्बाणौ चाक्षमालां चिन्मुद्रामपि बिभ्रतीम्। अष्टादशभुजे लक्ष्मी महाष्टादशपीठगे। भूमिनीलादि संसेव्ये स्वामि चित्तानुवर्तिनी। पद्मे पद्मालये पद्मपूर्णकुम्भाभिषेचिते। इन्दिरेन्दिन्दिरा भाक्षि क्षीरसागरकन्यके। भार्गवी त्वं स्वतन्त्रेच्छा वशीकृत जगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता। त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतम्। धनधान्याभिवृद्धिश्च सार्वभौम सुखोच्छ्रया। आन्दोलिकादि सौभाग्यं मत्ते भाति महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्या भोगबलाधिकम्। आयुरारोग्य सम्पत्तिरष्टैश्वर्यं त्वमेव हि। परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः। सदयापाङ्ग सन्दत्त ब्रह्मेन्द्रादिपदस्थितिः। अव्याहत महाभाग्यं त्वमेवाक्षोभ्य विक्रमः। समन्वयश्च वेदानामविरोधस्त्वमेव हि। निःश्रेयसपदप्राप्तिसाधनं फलमेव च। श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी। श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका। प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी। क्लीङ्कारार्धसवित्री च सौमङ्गल्यादिदेवता। श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतं पुनः। सनत्कुमार उवाच। एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः। नमद्भिरार्तैः दीनैश्च निःसत्त्वैर्भोगवर्जितैः। ज्येष्ठाजुष्टैश्च निःश्रीकैः संसारात् स्वपरायणैः। विष्णुपत्नी ददौ तेषां दर्शनं दृष्टितर्पणम्। शरत्पूर्णेन्दुकोट्याभधवलापाङ्गवीक्षणैः। सर्वान् सत्त्वसमाविष्टां चक्रे हृष्टा वरं ददौ। महालक्ष्मीरुवाच। नाम्नां साष्टसहस्रं मे प्रमादाद्वापि यः सकृत्। कीर्तयेत् तत्कुले सत्यं वसाम्याचन्द्रतारकम्। किं पुनर्नियमाज्जप्तुर्मदेकशरणस्य च। मातृवत्सानुकम्पाहं पोषकी स्यामहर्निशम्। मन्नाम स्मरतां लोके दुर्लभं नास्ति चिन्तितम्। मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यत। लुप्तवैष्णवधर्मस्य मर्द्वतेष्ववकीर्णिनः। भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां जपोऽपि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवर्जितः। जपेत् साष्टसहस्रं मे नाम्नां प्रत्यहमादरात्। साक्षादलक्ष्मी पुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा। अप्रयत्नोऽपि मूढोऽपि विकलः पतितोऽपि च। अवशात् प्राप्नुयात् भाग्यं मत्प्रसादेन केवलम्। स्पृहेयमचिरार्देव वरदानाय जापिनः। ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवम्। सनत्कुमार उवाच। इत्युक्त्वान्तर्ददे लक्ष्मीर्वैष्णवी भगवत्कला। इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितम्। स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तदेतत् प्रवदाम्यद्य लक्ष्मी नाम सहस्रकम्। योगिनः पठत क्षिप्रं चिन्तितार्थानवाप्स्यत। गार्ग्य उवाच। सनत्कुमार योगीन्द्र इत्युक्त्वा सदयानिधिः। अनुगृह्य ययौ क्षिप्रं तांश्च द्वादश योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः। अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे। पौर्णमास्याममायां च सर्वकाले विशेषतः। जपेद्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। इति श्री लक्ष्मी सहस्रनाम स्तोत्रं समाप्तम्। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेववनिता लोकैकदीपाङ्कुरा श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्रगङ्गाधरा त्वां त्रैलोक्यकुटुम्बिनी सरसिजा वन्दे मुकुन्दप्रिया वन्दे मुकुन्दप्रिया। मातर्नमामि कमले कमलायताक्षी श्रीविष्णु हृत्कमलवासिनी विश्वमातरम्। क्षीरोदजे कमलकोमलगर्भगौरे लक्ष्मी प्रसीद सततं नमतां शरण्ये लक्ष्मी प्रसीद सततं नमतां शरण्ये।